श्रीमन्त्रमार्पण गोविन्दानि गोविन्द गोविन्द। तृतीयोऽध्यायः श्रीभगवानुवाच आसीत् काशीपुरे रम्ये कश्चित् विप्रो निर्धनः क्षुद्रभ्यां व्यातो भूत्वा नित्यं ब्राह्मभूतले दुःखितं ब्राह्मणं दृष्ट्वा भगवान् ब्राह्मणप्रियः वृद्धब्राह्मणरूपस्त्वं वप्रच्छद्विजमादरात् किमर्थं भ्रमसे विप्रावके नित्यं सुदुःखितः कारणं श्रोतुमिच्छामि कथ्यतां द्विजसत्तम। ब्राह्मण उवाच ब्राह्मणोऽति दरिद्रोऽहं भिक्षार्थं वै भ्रमैमकीम् अस्मादसख्यात् दारिद्र्यात् मोचने द्विजसत्तम। उपायं यदि जानासि कृपया कथय प्रभो। वृद्ध ब्राह्मण उवाच सत्यनारायणो विष्णुर्वाञ्छितार्थफलप्रदः तस्य त्वं भोजनं विप्र कुरुष्व व्रतमुत्तमं यत् कृत्वा सर्वदुःखेभ्यो मुक्तो भवति मानवः विधानं च व्रत